ध्रां मरुतो विष्णुरग्नेः ममान्तरिक्षं मृगोपमक्षुमज्जह्वाद पवतां कामे अस्मिन् मयि देवाद्रविणमादयन्तां मया क्षीरस्तमहि देवहूतिः दैव्याहूतारमनिषं तपूर्वे निष्ठास्यामतनुवस्तु वीराः येनो मानिगाङ्गतमश्चनाहं विश्वे देवासो अधिभूतिदामे येनो मानिगाङ्गतमश्चनाहं विश्वे देवासो अधिभूतिदामे देवी एषु दुर्वेरुणकृणुदा विश्वे देवासो यवीरयत्वं महात्मये मजया मातनोभिर्मारतमद्विषदे सोमराजन् अग्निर्मन्युं प्रतिनिधत्पदस्ताददत्थ गोपाः परिपायनस्तं प्रत्यञ्च यन्त्रजगतः पुनस्ते महिषां चित्तं प्रपदाभिनेषद धातादातना भुवनस्य यत्पतिर्देवागुं सवितारमभिमादिशाहम् इमं यज्ञमश्विनो वा बृहस्पतिर्देवाः पान्तुयतमानो निर्ताद् पूर्वव्यजानो मयिषिरमुकुन्मतस्मिन् हवे बृहोदप्रोक्ष ननः परायै अर्यश्वमुडियेन्द्रमानोरेषो मा परदाः येन समत्नामदे भवन्तिन्द्राग्नेभ्यः मम भाजामहे तान् देवीं वाजमजे